नमो नमः मित्राणि। सरल संस्कृत भाषा शिक्षणे सर्वेषां पुनः एकवारम् अहं स्वागतं करोमि। गतदिवसे गतसम्भाषणं वयं पठितवन्तः। इदानीं किञ्चित् नूतनं वयं पठामः। बालकः, एकः बालकः अस्ति, सः किं किं करोति इति वयम् अग्रे पठामः। बालकः गच्छति, बालकः पठति, बालक पढ़ता है। बालकः लिखति, बालक लिखता है। बालकः खादति, बालक खाता है। बालकः पिबति, बालक पीता है। बालकः क्रीडति, बालक खेलता है। इदानीं पश्यन्तु मित्राणि, अत्र अहम् उत्तमपुरुषे अस्ति, तर्हि अहम् इति हिन्दी अर्थं भवति मैं। अहं गच्छामि, मैं जाता हूँ। अहं पठामि, मैं पढ़ता हूँ। अहं लिखामि, मैं लिखता हूँ। अहं खादामि, मैं खाता हूँ। अहं पिबामि, मैं पीता हूँ। अहं क्रीडामि, मैं खेलता हूँ। भवान् इति हिन्दी अर्थं भवति आप। पुल्लिङ्गस्य कृते वयं प्रयोगं कुर्मः। भवान् गच्छतु, आप जाओ। भवान् पठतु, आप पढ़ो। भवान् लिखतु, आप लिखो। भवान् खादतु, आप खाओ। भवान् पिबतु, आप पियो। भवान् क्रीडतु, आप खेलो। मित्राणि, भवन्तः अवगतवन्तः इति अहं चिन्तनं करोमि। वयम् अग्रे चलामः। किञ्चित् सरल संस्कृत सम्भाषणं वयं पठामः। पश्यन्तु मित्राणि, अत्र लिखितमस्ति बालकः, सः, एषः, कः, भवान्, अहम् इति क्रियापदं लिखितमस्ति गच्छति। बालकः गच्छति, सः गच्छति, एषः गच्छति, कः गच्छति, भवान् गच्छति इति उत्तमपुरुषे अपि अस्ति अहम्। अहम् इत्युक्ते हिन्दी अर्थं भवति अहं, मैं। अहं गच्छामि, मैं जाता हूँ। वयम् अग्रे चलामः। उपरि लिखितं ये शब्दाः सन्ति ते सर्वे शब्दाः पुल्लिङ्गे सन्ति। इदानीं अधः लिखितानि शब्दानि सन्ति, ते सर्वे शब्दाः स्त्रीलिङ्गः शब्दाः सन्ति। बालिका गच्छति, सा गच्छति, एषा गच्छति, का गच्छति, भवती गच्छति, अहं गच्छामि। स्त्रीलिङ्गस्य कृते वयं प्रयोगं कुर्मः। अधः लिखितमस्ति वाहनं गच्छति, ततः गच्छति, एतत् गच्छति, किं गच्छति, वाहनं गच्छति, अहं गच्छामि। अग्रे चलामः। आगच्छति वा? अत्र पश्यन्तु मित्राणि, एकं, द्वे, त्रीणि, चत्वारि, पञ्च, षड्, सप्त, अष्ट, नव, दश, एकादश, द्वादश, त्रयोदश, चतुर्दश, पञ्चदश, दश, विंशतिः, त्रिंशत्, चत्वारिंशत्, पञ्चाशत्, षष्टिः, सप्ततिः, अशीतिः, नवतिः,
शतं। मित्राणि, भवन्तः संख्याशब्दः इति अवगतवन्तः इति अहं चिन्तनं करोमि। वयम् अग्रे चलामः। समयज्ञानम्। इदानीं वयं सरलरूपेण सरल समयज्ञानम् इदानीं वयं पठामः। मित्राणि, यदि समय 5 भवति, 5 बज रहे हैं तो 5 इदानीं समय भवति 6 6 बज रहे हैं, 7 बज रहे हैं 7 9 8 10 11 12 5 मित्राणि, वयम् अग्रे चलामः। यदि 5:15 बज रहे हैं, 5:15 हो रहे हैं, सपाद 5 सपाद 6 सपाद 8 सपाद 7 सपाद 9 सपाद 11 सवा 11 इत्युक्ते 11:15 सपाद 11 सपाद 10 सपाद 12 सपाद 5 मित्राणि, अत्र पश्यन्तु। अत्र यदि 5:30 5:30 बजते हैं, 5:30 6:30 8:30 7:30 9:30 इत्युक्ते 9:30 11:30 इत्युक्ते 11:30 10:30 इत्युक्ते 10:30 12:30 इत्युक्ते 12:30 5:30 इत्युक्ते 5:30 मित्राणि, वयम् अग्रे चलामः। इदानीं यदि 4:45 समय भवति, 4:45 यदि समय भवति, तर्हि वक्तुं शक्नुमः वयं पादोन् 5 पादोन् 6 पादोन् 8 पादोन् 9 क्षम्यतां मित्राणि, पादोन् 7 पादोन् 9 पादोन् 11 पादोन् 10 पादोन् 12 अर्थात 11:45 11:45 पादोन् 5 अर्थात 4:45 मित्राणि, वयम् अग्रे चलामः। मित्राणि, भवन्तः अवगतवन्तः कि समय यदि समय भवति 1 बज रहे हैं तो 1:15 सवा के लिए सपात, आधे के लिए सार्ध, पौने के लिए पादोन। यदि समय 1:05 हो रहे हैं तो 5 अधिका 1:15, 1:10 हो रहे हैं तो 10 अधिका 1:15। यदि 1 में 5 मिनट की देर है तो क्या कहेंगे मित्राणि? पंचोन 1:15। 10 में अगर 1 मिनट की देर है, 1 बजने में अगर 10 मिनट की देर है तो दशोन 1:15 वयं वदामः। मित्राणि, धन्यवादः। पुनः संस्कृत संभाषण कक्षायां पुनः वयं मिलिष्यामः। धन्यवादः। नमो नमः।